अथ श्री पंचमुखी हनुमान कवचः। श्री गणेशाय नमः। ओम अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्र कीलकं क्रुं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ओम अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्र कीलकं क्रुं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ओम अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्र कीलकं क्रुं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच
अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनम् पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ॐ अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौ कीलकं क्रूं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनम् पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ॐ अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौ कीलकं क्रूं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम्
अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनम् पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ॐ अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौ कीलकं क्रूं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनम् पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ॐ अस्य श्री पंचमुख हनुमत कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौ कीलकं क्रूं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनम् पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं शौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम्
ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ॐ अस्य श्री पंचमुख हनुमत् कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्र कीलकं क्रुं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। ॐ अस्य श्री पंचमुख हनुमत् कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्र कीलकं क्रुं कवचं क्रय अस्त्राय फट इति दिग्बन्धः। श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युमतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतु वानरं वक्त्रं कोटिसूर्यसमप्रभं दृष्टाकरालवदनं भ्रिकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोपुष्पं भीषणं भयनाशनं पश्चिमं गारुणं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल जलरोगादिकन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं
भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्।